श्री दरिद्रनाशन विष्णुस्तोत्रम्। मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधर्मीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणाम् अपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि तम् अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितम् योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयम् नमामि भक्तप्रियमीश्वरं हरिं मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधर्मीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणाम् अपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि तम् अनन्तमव्यक्तमतीन्द्रियं विभुं
स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयम् नमामि भक्तप्रियमीश्वरं हरिं मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणम् क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधर्मीशमीश्वरम् नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणाम् अपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि तम् अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितम् योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयम् नमामि भक्तप्रियमीश्वरं हरिं मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधर्मीशमीश्वरम् नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणाम् अपि कारणं हरिं
नमामि लोकत्रयकर्मसाक्षिणं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकम् नमामि विष्णुं सततं नमामि तम् अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरम् तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधर्मीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणाम् अपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकम् नमामि विष्णुं सततं नमामि तम् अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिं मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधर्मीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं
पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणाम् अपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि तम् अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितम् योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयम् नमामि भक्तप्रियमीश्वरं हरिं मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधर्मीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणाम् अपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि तम् अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितम् योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयम् नमामि भक्तप्रियमीश्वरं हरिं मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं
नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधर्मीशमीश्वरम् नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणाम् अपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि तम् अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितम् योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयम् नमामि भक्तप्रियमीश्वरं हरिं मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायतेक्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधर्मीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणाम् अपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि तम् अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितम् योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितं
अणोरणीयां समवृद्धिमक्षयम् नमामि भक्तप्रियमीश्वरं हरिं। मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधर्मीशमीश्वरम् नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणाम् अपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि तम् अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितम् योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयम् नमामि भक्तप्रियमीश्वरं हरिं। मार्कण्डेय उवाच नरं नृसिंहं नरनाथमच्युतं प्रलम्बबाहुं कमलायते क्षणं क्षितीश्वरैरर्चितपादपङ्कजं नमामि विष्णुं पुरुषं पुरातनं जगत्पतिं क्षीरसमुद्रमन्दिरं तं सारङ्गपाणिं मुनिवृन्दवन्दितं श्रियः पतिं श्रीधर्मीशमीश्वरं नमामि गोविन्दमनन्तवर्चसम् अजं वरेण्यं जनदुःखनाशनं गुरुं पुराणं पुरुषोत्तमं प्रभुं सहस्रसूर्यद्युतिमनन्तमच्युतं नमामि भक्त्या हरिमाद्यमाधवम् पुरस्कृतं पुण्यवतां परां गतिं क्षितीश्वरं लोकपतिं प्रजापतिं परम्पराणाम् अपि कारणं हरिं नमामि लोकत्रयकर्मसाक्षिणं यो नारसिंहं वपुरास्थितो महान् सुरो मुरारिर्मधुकैटभान्तकृत् समस्तलोकार्तिहरं हिरण्यकं नमामि विष्णुं सततं नमामि तम्
अनन्तमव्यक्तमतीन्द्रियं विभुं स्वे स्वे हि रूपे स्वयमेव संस्थितं योगेश्वरैरेव सदा नमस्कृतं नमामि भक्त्या सततं जनार्दनम् आनन्दमेकं विरजं विदात्मकं वृन्दालयं योगिभिरेव पूजितम् अणोरणीयां समवृद्धिमक्षयं नमामि भक्तप्रियमीश्वरं हरिम्।